पान्तुओ जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यनगरस्तम्भाः चत्वारो हरिबाहवः। अद्य विचारणीयं वर्तते काव्यस्वरूपम्। काव्यकारणप्रसंगे ज्ञातं यत् शक्तिः, निपुणता, अभ्यासश्च एते त्रयः मिलित्वा एव प्रतिभां जनयन्ति। तद्वारा काव्यं प्रति कारणं भवन्ति च। एतेषु त्रिषु जनकत्वं वर्तते। काव्यजनकत्वं, प्रतिभाद्वारा काव्यजनकत्वम् एतेषु त्रिषु वर्तते। किन्तु स्वरूपयोग्यत्वं प्रत्येकं वर्तते। अतः प्रत्येकं यत्र हेतुपदेन व्यवहारः तत्र स्वरूपयोग्यता रूपा हेतुता ज्ञातव्या, मम्मटेन तु जनकता रूपा हेतुता उक्ता। एवं शक्ति निपुणताभ्यासानां दंडचक्रादि न्यायेन काव्यं प्रति कारणता अस्ति इति पूर्वं प्रतिपादितम्। अग्रे काव्यप्रकाशकारः लिखति, एवं अस्य कारणम् उक्त्वा स्वरूपम् आह। अस्य काव्यस्य अनेन प्रकारेण कारणम् उक्तम्। इदानीं ग्रंथकृत ग्रंथकारः मम्मटः अस्य काव्यस्य स्वरूपम् आह वदति। अत्र स्वरूप शब्दस्य अर्थः लक्षणम् इति प्रायेण अनेकैः टीकाकारैः अर्थः क्रियते। स्वं रूप्यते पृथक्तया अन्येभ्यः ज्ञाप्यते येन तत्स्वरूपं लक्षणम् असाधारणः धर्मः एव लक्षणं भवति। एवं असाधारण धर्मः इति स्वरूपपदस्य अर्थः इति कैश्चित् टीकाकारैः व्याख्यातम्। तत्र अन्ये विशेषरूपेण विवरणकारः अत्र प्रतिपादयति यत् काव्यस्य स्वरूपं तु वस्तुतः मम्मटेन लोकोत्तरवर्णना निपुण कविकर्म इति वचनेनैव सूचितं काव्यस्वरूपं काव्यलक्षणम्। इदानीं लोकोत्तरा या वर्णना वर्तते तस्यां लोकोत्तरवर्णनायां नैपुण्यं कथं भवेत्, अर्थात या वर्णना वर्तते तस्यां वर्णनायां लोकोत्तरत्वस्य प्रयोजकं साधकं तत्त्वं किं वर्तते। लोकोत्तर वर्णना निपुण कवि कर्म काव्यम इति उक्तम। तत्र वर्णनायां या लोकोत्तरता आगच्छति सा कथम आगच्छति तत् अनेन प्रतिपाद्यते इति विवरणकारस्य कथनं वर्तते। दोष परिवर्जनेन गुणोपादानेन अलंकारोपादानेन च वर्णनायां लोकोत्तरता सिद्ध्यति इति विवरणकारस्य अभिप्रायः।
प्रतीयते। तेन लिखितं स्वरूपं कविकर्मणः लोकोत्तरवर्णनानैपुण्ये वर्णनायाः लोकोत्तरत्वे च प्रयोजकं वर्तते। दोषाभावादिना लोकोत्तर वर्णनायां निपुणता कविना आसाद्यते एवं च वर्णना लोकोत्तरा जायते। अस्तु, इदानीं काव्यप्रकाशस्य काव्यस्वरूपप्रतिपादकं यत् वाक्यं तद्विचारणीयं भवति। एतत् प्रसिद्धम् एव वर्तते। तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि इति। अत्र तत्पदेन लक्ष्यं काव्यं परामृश्यते। काव्यं यशसे अर्थकृते इति कारिकायां काव्यपदं यत् प्रयुक्तं तदेव तत्पदेन अत्र परामृष्टम्। शब्दार्थौ इति विशेष्य दलं वर्तते, अतः शब्दार्थौ तत् काव्यम् इति निष्कर्षः भवति। शब्दार्थौ इत्यत्र द्वन्द्वसमासः वर्तते। द्वन्द्वसमासे उभयोः प्राधान्यं भवति। शब्दश्च अर्थश्च शब्दार्थौ। शब्दार्थौ इत्यत्र द्विवचनं, तत् इत्यत्र एकवचनम्। अनेन एकवचनेन सूच्यते यत् काव्यत्वं न केवले शब्दार्थे अस्ति, काव्यत्वं न केवले शब्दे वर्तते, नापि च केवले अर्थे भवति, अपितु शब्दार्थयुगले भवति। काव्यत्वं व्यासज्यवृत्त्या तिष्ठति, व्यासक्तं वर्तते काव्यत्वम्। अतः केवलः शब्दः, केवलश्च अर्थः काव्यमिति वक्तुं न शक्यते। अलङ्कारकाराः ये आचार्याः सन्ति ते केचन काव्यलक्षणे शब्दं विशेष्य रूपेण निवेशयन्ति। यथा रमणीयार्थप्रतिपादकः शब्दः काव्यम्, इष्टार्थव्यवच्छिन्ना पदावली काव्यम्, वाक्यं रसात्मकं काव्यम्। अत्र काव्यत्वम् अर्थविशेष विशिष्टे शब्दे स्वीकृतम्, किन्तु मम्मटः काव्यलक्षणे शब्दार्थयोः तुल्यरूपेण निवेशं करोति। रसं प्रति शब्दार्थयोः गुणीभावः भवति। पूर्वमेव प्रतिपादितं यत् रसाङ्गभूतव्यापारप्रवणतया इत्यादि शब्दार्थयोः गुणभावेन। वेदे शब्दस्य प्रधानता, पुराणादिषु अर्थस्य प्रधानता, किन्तु शब्दार्थयोः रसं प्रति गुणत्वं भवति, उपायत्वेन गुणत्वं भवति। अतः रसाभिव्यञ्जकत्वम् उभयोः समानरूपेण लभ्यते। अतः द्वन्द्वसमासे उभयोः समानतामेव रसाभिव्यञ्जनं प्रति प्रदर्शयितुं द्वन्द्वसमासे उभयोः निर्देशः कृतः अत्र वर्तते। अनुभूयते च क्वचित्
अर्थचमत्कृत्या उपस्कृता शब्दचमत्कृतिः एव प्रधानं भवति। शब्दे एव सहृदयस्य चेतसः विश्रामः भवति क्वचन अर्थविशिष्टे शब्दे। यथा यदि यमकालङ्कारः भवति नवपलाशपलाशवनं पुरः, तर्हि अत्र अर्थोऽपि वर्तते, अर्थजन्यापि चमत्कृतिः अस्ति, अर्थेऽपि सहृदयचेतसः विश्रान्तिः भवति। किन्तु पारयन्तिकः यत्र विश्रान्तः पलाश इति शब्दे एव भवति। एवं शब्दालङ्कारे शब्दगतध्वनौ प्रायेण शब्दे एव चमत्कृतेः विश्रान्तः भवति। अतः क्वचित् शब्दस्य प्राधान्यं भवति। एवं अर्थस्य प्राधान्यं यत्र शब्दचमत्कृत्या उपस्कृता अर्थचमत्कृतिः एव प्रधानभूता भवति। अर्थे एव सहृदयचेतः विश्राम्यति, तत्र अर्थस्य प्राधान्यं भवति। एवं क्वचन अर्थविशिष्टे शब्दे क्वचन शब्दविशिष्टे अर्थे च विश्रान्तिधामता भवति। तस्मात् कारणात् द्वन्द्वेन अत्र निवेशः कृतः शब्दार्थयोः। किंच भामहादयः शब्दार्थौ सहितौ काव्यम् इति शब्दार्थौ इति उभयोः द्वन्द्वसमासे एव निवेशः भामहादिभिः कृतः। एवं कवयः अपि शब्दार्थौ एव काव्यम् इति स्वीकुर्वन्ति। यथा कालिदासः वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये इति उक्तम्। अत्र वागर्थ पदेन काव्यम् एव गृहीतं वर्तते, यत् काव्यज्ञानाय काव्यप्रतिपत्तये पार्वती परमेश्वरौ अहं कालिदासः वन्दे। एवं महाकवि माघः शिशुपालवधस्य द्वितीये सर्गे उद्धव बलराम संवादे वदति यत् विद्वान् पुरुषः यः भवति स केवलः भाग्यवादी न भवति, नापि च केवल पौरुषवादी भवति। कदाचित् स भाग्यम् अनुसरति, कदाचित् च स पौरुषम् अनुसरति। यथा अर्थात विद्वान् पुरुषः भाग्य पौरुषयोः समन्वयं करोति, समुच्चयं स्वीकरोति। यथा कविः शब्दम् अर्थं च इति उभौ समानरूपेण काव्ये गृह्णाति, उभयोः समानं महत्त्वं प्रयच्छति। तत्र शिशुपालवधे अस्ति नालम्बते दैष्टिकतां न निषीदति पौरुषे शब्दार्थौ सत्कविरिव द्वयं विद्वान् अपेक्षते। एवं महाकवीनामपि पक्षः यत् शब्दार्थौ काव्यं, भामह ध्वनिकारादीनामपि शब्दार्थौ काव्यम् इति पक्षः। एतदेव समाश्रित्य मम्मटेन शब्दार्थौ तत् इति उक्तम्। अत्र शब्दपदेन शब्दत्वजातिः, अर्थपदेन अर्थत्वजातिः ग्राह्या। अन्यथा एकस्मिन्नेव पदे काव्यत्वं स्यात्। पदरूपं शब्दांशम् आदाय पदव्यक्तिरूपम् अर्थम् आदाय अर्थव्यक्तिरूपं वार्थम् आदाय इति केचन वर्णयन्ति। वस्तुतः अत्र शब्दशब्देन
वस्तुतः वाक्यं ग्राह्यम् अर्थशब्देन वाक्यार्थः ग्राह्यः वाक्यवाक्यार्थौ तत् यतो हि सगुणत्वादिकं यत् विशेषणं प्रत्यं वर्तते तत् एकस्मिन् पदे एकस्मिन् अर्थे च न संगच्छते। अतः शब्दार्थौ तत् वाक्यवाक्यार्थौ तत् तत्रापि जातिः तु स्वीकरणीया एव। एवं कीदृशौ शब्दार्थौ तत् काव्यं भवति तत्र उच्यते यत् अदोषौ न दोषः ययोः तौ अदोषौ। एवं अत्र बहुव्रीहि समासः स्वीकरणीयः। दोषः कः भवति तो मुख्यार्थहतिः दोषः। मुख्यार्थपदेन अत्र रसः गृह्यते, अतः रसापकर्षकः यः पदार्थः स दोषः भवति। अतएव अन्यैः अपि उक्तम् उद्देश्य प्रतीति प्रतिबंधकः दोषः। उद्देश्य प्रतीति प्रतिबंधकत्वं दोषत्वं। येषु पदार्थेषु उद्देश्या या वर्तते काव्यस्य उद्देश्या लक्ष्यभूता या वर्तते रसप्रतीतिः, तत्र रसप्रतीतौ यः पदार्थः विघ्नं करोति स दोषः उच्यते। रसप्रतीति विघ्नकारित्वम् एव अस्ति दोषः। एतादृशः दोषः ययोः शब्दार्थयोः न भवेत् तौ शब्दार्थौ काव्यम्। अनेन एवं प्रतिपादितं यत् काव्ये दोषाभावः भवेत्। यदा दोषाभावः भवति तदैव वर्णनायां लोकोत्तरत्वं संपद्यते। इत्थं दोषरहितौ शब्दार्थौ काव्यम् इति सिद्धं भवति। पूर्वं प्रतिपादितं यत् शब्दार्थौ इति शब्दार्थयुगलं ग्राह्यम्। शब्दार्थयुगले काव्यत्वं वर्तते। अत्र दोषः यः भवति स कश्चन पदगतः, पदांशगतः एवं वाक्यगतः, कश्चन अर्थगतः, कश्चन रसमात्रगतः। ईशां दोषाणां यथा चित्तसंस्कृतित्वदोषः अस्ति तस्य आश्रयः पदं भवति, किन्तु अत्र तस्य आश्रयत्वेन शब्दार्थयुगलरूपं काव्यम् उक्तम्। एवं पदमात्रवृत्तेः चित्तसंस्कृतित्वस्य शब्दार्थयुगलवृत्तित्वं लक्षणया बोद्धव्यम्। एवं रसमात्रगताः ये दोषाः ते दोषाः वाच्यार्थरूपे अर्थे यदि भवन्ति तर्हि तत्रापि उपचारः आश्रयणीयः। अस्तु एवं दोषाभावौ भाववन्तौ शब्दार्थौ काव्यम् इति फलितम्। पुनश्च कीदृशौ शब्दार्थौ काव्यं तर्हि उच्यते सगुणौ। गुणाः सन्ति अनयोः इति सगुणौ, अथवा गुणैः सह वर्तेते इति सगुणौ। तेन सहेति तुल्ययोगे इति सूत्रेण सगुणौ इति पदे बहुव्रीहिः समासः वर्तते। अर्थात गुणवन्तौ शब्दार्थौ काव्यम्
इति अर्थः सम्पद्यते। अत्र शंका भवति, गुणानाम् आश्रयः रसः एव भवति इति मम्मटेन अष्टमे उल्लासे प्रतिपादितं, ये रसस्यांगिनो धर्माः शौर्यादय इवात्मनः उत्कर्षहेतवस्ते स्युः रचलस्थितयो गुणाः इति। तत्र रसास्वाद समये त्रिधा चित्तवृत्तिः भवति। कदाचित् चित्तं द्रुतं भवति, कदाचित् दीप्तं भवति, कदाचित् च विकसितं भवति। एवं द्रुतेन दीप्तेन विकसितेन च चेतसा रसः आस्वाद्यते। अतएव काव्यप्रकाश विवरणे प्रतिपादितं वर्तते, यत् आस्वाद्यमाने रसे भावे च तिस्रः अवस्था भवन्ति चेतसः द्रुतेन दीप्तेन व्याप्तेन च चेतसा रसः आस्वाद्यते। एतादृश द्रुतिजनकत्वं दीप्तिजनकत्वं विकासजनकत्वं च रसे भवति। श्रृंगारादि रसे द्रुतिजनकत्वं अर्थात श्रृंगारे करुणे शांते च द्रुतिजनकत्वं, वीरे बीभत्से रौद्रे च दीप्तिजनकत्वम् एवं विकासजनकत्वं शेषेषु रसेषु किंच विकासजनकत्वं सर्वत्र प्रायेण स्वीक्रियते। एवं अलंकारशास्त्रे गुणविषये अनेके विचाराः सन्ति। तत्र ध्वनिवादी मते यदि विचारं कुर्मः तर्हि अत्र मतत्रयम् आगच्छति। गुणाः के भवन्ति तर्हि एके वदन्ति, यथा मम्मटः कथयति, रसगतं द्रुत्यादि कारणत्वं यत् वर्तते स एव गुणः अस्ति। एतादृक् द्रुतिजनकत्वं रसेष्वेव भवति, न तु शब्दे न च अर्थे। शब्दार्थयोस्तु एतादृक् द्रुत्यादिजनकत्वम् आरोपितं मन्यते। एवं रसमात्रनिष्ठं द्रुत्यादि चित्तवृत्तिजनकत्वं गुणः वर्तते इति एकं मतम् आयाति। अपरं मतं वर्तते, नहि द्रुत्यादयः एव वस्तुतः गुणाः सन्ति। रसजन्याः याः द्रुति दीप्ति विकासनामानः चित्तवृत्तयः सन्ति, ताः चित्तवृत्तयः एव गुणशब्देन ग्राह्याः। एवं रसे एतासां द्रुत्यादीनां जनकता संबंधेन आरोपः वर्तते। एवं रसेपि एते द्रुत्यादिरूपाः गुणाः वस्तुतः आरोपिताः एव सन्ति इति गुणनिरूपण प्रसंगे द्वितीयोद्योते अभिनव गुप्त प्रणीत ध्वन्यालोकलोचने स्पष्टम इदं वर्तते। एवं द्रुत्यादयः चित्तवृत्तयः एव रसजन्याः द्रुत्यादि चित्तवृत्तयः एव गुणाः सन्ति। जनकता संबंधेन ते रसे आरोपिताः इति द्वितीयं मतं वर्तते। किन्तु पंडितराज जगन्नाथः कथयति यत् द्रुत्यादि प्रयोजकत्वं सर्वत्र स्वीकार्यं, शब्दे अर्थे किंच रसे
सर्वत्र द्रुत्यादि चित्तवृत्ति प्रयोजकत्वं यत् वर्तते शब्दादिषु स एव गुणः वर्तते। एवं गुणः न रसमात्राश्रयः इति पंडितराजस्य मतं वर्तते। प्रयोजकता संबंधेन द्रुत्यादिकम् एव गुणः अथवा द्रुत्यादि जनकत्वं गुणः द्रुत्यादि प्रयोजकत्वं साक्षात् परंपरया वा जनकत्वं यदस्ति तदेव गुणशब्देन उच्यते। एवं शब्दार्थयोः गुणस्य स्थितिः परंपरयापि संभवति। तत्र मम्मट मते परंपरया वर्तते शब्दार्थयोः। एतन्मते तु गुणाः रसमात्रस्य धर्माः सन्ति, ते द्रुत्यादि चित्तवृत्ति जनकत्व रूपाः ते सन्ति। अतएव उक्तम् आह्लादकत्वं माधुर्यं श्रृंगारे द्रुति कारणम्। तत्र द्रुति कारणम् इति उक्तं कारणपदं तत्र कारणत्वपरं वर्तते। अतः द्रुति कारणत्वम् एव तत्र गुणः अस्ति। अत्र काव्यप्रकाशस्य विचारः चलति। अतः मम्मटमतेन एतदेव मन्तव्यं यत् गुणाः रसमात्रनिष्ठाः ते व्यंजके शब्दे अर्थे च आरोपिताः सन्ति। व्यंजकता संबंधेन ते तत्र शब्दे अर्थे अर्थात शब्दार्थ युगल रूपे काव्ये ते तिष्ठन्ति इति अभिप्रायः। अतएव गुणवृत्त्या पुनस्तेषां वृत्तिः शब्दार्थयोर्मता इति मम्मटेन उक्तम्। सगुणौ इति पदेन बोधितं यत् गुणाः माधुर्यादयः ययोः शब्दार्थयोः व्यंजकता संबंधेन स्वव्यंजकत्व संबंधेन तिष्ठन्ति तौ शब्दार्थौ काव्यम्। एवं गुणाभिव्यंजकौ शब्दार्थौ काव्यम् इति पर्यवसितं फलितं भवति। एवं दोषाभाववन्तौ गुणाभिव्यंजकौ शब्दार्थौ काव्यम् इति इदानीं यावत् निष्कर्षः जातः। सगुणौ इति कथनेन सूचितं यत् रसः तात्पर्यभूतः कवेः भवेत् अथवा न भवेत्, किन्तु गुणाभिव्यंजकौ यदि शब्दार्थौ तत्र सन्ति अलङ्काराश्च सन्ति तत्रापि काव्यत्वम् इष्टं वर्तते। यथा चित्रकाव्यं वर्तते स्वच्छन्दोच्छलदच्छकच्छकुहरच्छाते तराम्बुच्छटा इत्यादि। अत्र भावः भागीरथी विषयकः भावः प्रतीयते, किन्तु तत्र कवेः तात्पर्यं नास्ति। कवेः तात्पर्यं तु तत्र अनुप्रासयोजनायां वर्तते। अत्र अनुप्रासः अस्ति, अलङ्कारः वर्तते। एवं विनिर्गतं मानदमात्ममन्दिरात् इत्यादौ उत्प्रेक्षायाः एव निबन्धने कविः संलग्नः वर्तते। कवेः तत्र प्रवृत्तिः या वर्तते काव्यकरणे, तस्याः प्रवृत्तेः मुख्यः विषयः अस्ति उत्प्रेक्षालङ्कारः। अतः उत्प्रेक्षालङ्कारः तत्र वर्तते, तत्र अर्थस्य गुणाभिव्यंजकता अस्ति। एवं च स्वच्छन्दोच्छलदच्छ इत्यत्र ओजो गुणव्यंजकता यत्र अस्ति। यद्यपि ओजो गुणस्य आश्रयः रसः तत्र नास्ति, किन्तु ओजो गुणव्यंजकत्वम् अत्र दीर्घसमासादौ स्वीकृतं वर्तते। इत्थं सगुणौ इति कथनेन सूचितं
यत् यत्र रसः तात्पर्य विषयः नास्ति किंतु गुणाभिव्यंजको शब्दो यदि भवतः अलंकारो तर्हि तत्रापि काव्यत्वम् इष्टं वर्तते, तत्रापि काव्यत्वं स्वीकृतं भवति। पुनः कीदृशो शब्दार्थो काव्यं तर्हि उच्यते अनलंकृति अपि। क्वचित् पुनः क्वापि इति अस्ति, अत्र अपि शब्दः यद्यपि क्व शब्दात् परत्वेन प्रयुक्तः तथापि अपि शब्दः अत्र अनलंकृति इति पदात् अनन्तरं योजनीयः। तेन भवति अनलंकृति अपि शब्दार्थौ। अनलंकृति इति पदं पुल्लिंगे प्रथमायाः द्विवचने वर्तते। यद्यपि अलंकृति शब्दः स्त्रीलिंगः वर्तते किंतु अत्र समासः वर्तते, अतः स्त्रीलिंगता तत्र नास्ति। वस्तुतः अत्र अलंकृति शब्दः नास्ति, अपितु अलंकृति शब्द घटितः अनलंकृति इति शब्दः वर्तते। अत्र न अलंकृतिः ययोः तौ शब्दार्थौ अनलंकृति इति विग्रह कर्तव्यः। एवं अत्रापि बहुव्रीहि समासः वर्तते। अत्र न अलंकृतिः, अत्र नय वर्तते न शब्दः, तेन अत्र ईषत् अर्थः ग्राह्यः। ईषत् किंचित्, यः पदार्थः ईषत् भवति स पदार्थः स्फुटः न भवति। यः तु बहुलः भवति, अत्यधिकः भवति, स तु दूरतः एव स्फुटतया प्रतीतः भवति। अतः ईषदर्थे नय वर्तते, तो ईषत्वेन अत्र स्फुटत्वं लभ्यते, अस्फुटत्वं लभ्यते। कि यह अस्फुटः तो अस्फुटतायां कारणं भवति, तत्र ईषत्वं मात्रायाः न्यूनत्वम्। अतः नयपदेन अत्र लभ्यते अस्फुट पदार्थः, अस्पष्ट पदार्थः। अग्रे अनलंकृति इति पदस्य घटकं पदद्वयं वर्तते, तत्र न इत्यस्य अर्थः जातः अस्फुट इति। पुनः अलंकृति पदं तत्र वर्तते। अत्र अलंकृति शब्दः करणसाधनः वर्तते। अत्र तिन् प्रत्ययः बाहुल्यकात् करणे स्वीकरणीयः। अलंक्रियते अनया इति अलंकृतिः। अलंकार शास्त्रे अलंकृति शब्दस्य द्विधा प्रयोगः लभ्यते। तत्र यदि तिन् प्रत्ययः भावे स्वीक्रियते तदा अलंकृति पदस्य अर्थः भवति सौन्दर्यम्। अतएव सौन्दर्यम् अलंकारः इति वामनेन प्रतिपादितम्। अपरः अर्थः अलंकार शब्दस्य अलंकृति शब्दस्य च सौन्दर्यस्य साधनम्। सौन्दर्यं येन जन्यते तस्य साधनम्। अत्र मम्मटस्य काव्यलक्षणे अलंकृति शब्दः सौन्दर्य साधनस्य बोधकः वर्तते। तत्रापि सौन्दर्य साधनानि बहूनि भवन्ति, किंतु अत्र अलंकृति शब्दः योगरूढ़ः स्वीकरणीयः। अतः अलंकृति शब्दस्य
काव्ये सौन्दर्यस्य आधायकानि यानि तत्त्वानि सन्ति अनुप्रासोपमादीनि तानि एव अत्र गृह्यन्ते। इत्थं स्फुटौ क्वचित् न भवतः सौन्दर्यसाधनरूपौ अलङ्कारौ यत्र तौ शब्दार्थौ काव्यम्। तौ अपि शब्दार्थौ काव्यम् अनलंकृति अपि अस्फुटालंकारौ अपि शब्दार्थौ काव्यम् इति अर्थः भवति। अत्र पुनः प्रश्नः भवति, अलंकाराणाम् अस्फुटत्वे कारणं किं वर्तते? केन कारणेन अलंकाराः क्वचित् स्फुटाः न भवन्ति? तत्र यः कौमारहरः स एव वरः इत्यादि यत् उदाहरणं दत्तं, तत्र नाना टीकाकारैः प्रदर्शितं यत् तेन प्रतीयते यत् अलंकाराणां कश्चन बोधकः शब्दः भवति। स शब्दः यदि तत्र साक्षात् प्रयुक्तः न भवति तर्हि तत्र अलंकाराणां स्फुटतया प्रतीतिः न भवति। एवं वाचक शब्दा प्रयोगः यः वर्तते, असौ अलंकाराणाम् अस्फुटत्वे कारणं भवति इति टीकाकृतां वचनैः निर्णेतुं शक्यते। यथा विभावनायाः वाचकः शब्दः भवति नय आदि। कारणाभावेपि कार्यस्य उत्पत्तिः विभावना उच्यते। तत्र कारणाभावस्य बोधकः नयादिः शब्दः यत्र साक्षात् प्रयुक्तः भवेत् तत्रैव विभावनायाः। एवं कार्याभावस्य वाचकः नयादि पदः यत्र साक्षात् प्रयुक्तः भवेत् तत्रैव विभावनायाः विशेषोक्तेश्च स्फुटत्वं स्वीकरणीयम् इति प्रतीयते। यथा धनिनोऽपि निरुन्मादाः युवानोऽपि न चञ्चलाः प्रभवोऽप्यप्रमत्तास्ते महामहिमशालिनः। अत्र निरुन्मादाः इत्यत्र निर इति अव्ययेन तत्र अभावः सूचितः। एवं अलंकारे अस्फुटत्वस्य कारणं तद्वाचक पदप्रयोगाभावः भवति इत्यर्थः आगच्छति। किन्तु सिद्धान्तसम्मतः अर्थः एष भवति स्वीकरणीयः यत् तात्पर्याविषयत्वम् एव अस्फुटत्वम्। कवेः तात्पर्यं यत्र अलंकार निबंधने भवति अलंकारम् एव योजयितुं प्रतिपादयितुं कविः कदाचित् काव्यकरणे प्रवर्तते। अतः कवितात्पर्यविषयता वर्तते स्फुटता। कवितात्पर्यविषयतायाः अभावः एव वर्तते अलंकारेषु अस्फुटता अथवा अस्फुटतायाः कारणम्। इत्थं तात्पर्यस्य विषयः
कवितात्पर्य विषयः अलङ्कृतिः यत्र न भवति तौ अपि शब्दार्थौ काव्यम् इत्यर्थः संपद्यते। और यत्र तु कवितात्पर्य विषयता भवति तत्र अलङ्कारौ स्फुटौ। यथा स्वच्छन्दोच्छल दच्छ कच्छ इत्यत्र कवेः एतत् काव्यप्रणयने प्रवृत्तिः अनुप्रासयोजनाय एव वर्तते। अतः कवितात्पर्य विषयता तत्र अनुप्रासे अस्ति। विनिर्गतं मानदमात्ममन्दिरात् इत्यत्र कवितात्पर्य विषयता तत्र उत्प्रेक्षालङ्कारे वर्तते। अतः कवितात्पर्या विषयः अलङ्कृतिः ययोः तौ अपि शब्दार्थौ काव्यम् इत्यर्थः भवति। पुनः उच्यते कुत्र तत् क्वापि क्वचिदपि। कुत्र क्वापि इत्यनेन तो यत्र रसे मुख्यं तात्पर्यं वर्तते कवेः। कविः रसमेव अभिव्यङ्क्तुं यत्र काव्यकरणे प्रवृत्तः भवति तत्र अलङ्काराः यदि स्वयम् आगच्छन्ति तर्हि आगच्छन्तु नाम, किन्तु तत्र कवितात्पर्य विषयता न भवति। अतः ते स्फुटतया न ते प्रतीयन्ते। अतएव आनन्दवर्धनेन प्रोक्तम् अस्ति यत् रसादि विवक्षा विरहः यत्र भवति केवलः अलङ्कारनिबन्धः, अलङ्कारस्य केवलस्य अलङ्कारस्य निबन्धः भवति तत् चित्रमुच्यते। यतो हि तत् आश्चर्यकारी भवति। अतः चित्रपदेन तद्व्यवहृतं वर्तते। तत्र चित्रस्य काव्यता अस्ति अथवा नास्ति यत्र विवादः अस्ति। आनन्दवर्धनतः प्रतीयते यत् तत्र तेन काव्यत्वं न स्वीकृतं। साहित्यदर्पणकृताः अपि चित्रस्य काव्यत्वं न स्वीकृतं, किन्तु काव्यप्रकाशकारः चित्रेपि काव्यत्वं स्वीकरोति। एवं क्वापि इति पदस्य अर्थः वर्तते स्फुटरसस्थले। रसस्य स्फुटत्वं तत्र नाम तात्पर्य विषयत्वम्। एवं अनलङ्कृति इत्यत्र नयपदेन ईषदर्थः ग्राह्यः। यत्र ईषत्वं भवति तत्र अस्फुटत्वं भवति, स्पष्टतया सोऽर्थः न प्रतीयते। अतः नयपदस्य फलितः अर्थः वर्तते अस्फुट इति। अतः अस्फुटा अलङ्कृतिः सौन्दर्यसाधनम् अनुप्रासोपमादिः ययोः तौ शब्दार्थौ काव्यम्। एतदेव आश्रित्य उच्यते दोषगुणालङ्काराः वक्ष्यन्ते। के दोषाः भवन्ति, के गुणाः सन्ति, के अलङ्काराः सन्ति, ते अग्रे प्रतिपादयिष्यन्ते। एतत् कथनम् आवश्यकं वर्तते यतो हि काव्यलक्षणे गुणदोषपदयोः प्रयोगः कृतः। गुणदोषपदार्थौ इदानीं ज्ञातौ न स्तः। अतः स्वरूपप्रतिपादकस्य वाक्यस्य अर्थः कथं स्यात्। पदार्थज्ञानं हि वाक्यार्थज्ञानं प्रति हेतुः उच्यते। अतएव उच्यते दोषगुणालङ्काराः वक्ष्यन्ते। अग्रे क्वापि
इति पदम यदस्ति तेन वदति क्वापि इति अनेन एतत् आह। कः तो ग्रंथकृति एतत् याह यत् सर्वत्र शालंकारौ। सर्वत्र शालंकारौ मने स्फुटालंकारौ। पुनः शब्दः कारिकायां प्रयुक्तः वर्तते। स पुनः शब्दः त्वर्थे वर्तते। तु शब्दस्य अर्थे वर्तते। अतः तु पदेन पुनः पदस्य व्याख्यानम् अत्र विधीयते। अतः उच्यते क्वचित्तु स्फुटालंकारविरहेपि। स्फुटालंकारस्य विरहः अर्थात अभावेपि। अत्र विरह शब्दः सर्वथा अभावम् अत्यन्ताभावं न सूचयति। तो स्फुटस्य अलंकारस्य क्वचन विरहः स्यात्। अनेन अलंकार योगेपि अपि शब्देन उच्यते स्फुटालंकार योगेपि काव्यत्वस्य तत्र हानिः न भवति। इत्थं काव्यस्वरूप प्रतिपादक वाक्यस्य अर्थः भवति यत् अदोषौ दोषरहितौ सगुणौ गुणाभिव्यञ्जकौ स्फुटरसस्थले अस्फुटालंकारौ अपि। अपि शब्देन स्फुटालंकारौ अपि शब्दार्थौ काव्यम् इति काव्य लक्षण प्रतिपादिकायाः कारिकायाः अभिप्रायः वर्तते। तत्र प्रारंभे एव उक्तं यत् तददोषौ इत्यादि या कारिका वर्तते अनया कारिकया काव्यस्य लक्षणम् असाधारण धर्मः प्रतिपाद्यते इति प्रायेण समे टीकाकाराः स्वीकुर्वन्ति। किन्तु विवरणकारप्रभृतयः स्वीकुर्वन्ति यत् लोकोत्तरवर्णना निपुणं कविकर्म एव काव्यम् इति काव्यलक्षणं वृत्तौ सूचितम्। अनेन तु लोकोत्तरवर्णनायां निपुणता कथम आगच्छति कवौ। वर्णना या वर्तते सा लोकोत्तरा कथम संपद्यते। यतो हि वर्णना या भवति सा वर्णना तु शास्त्रान्तरेपि भवति। यस्य कस्यचिदपि पदार्थस्य पदार्थानां वा वर्णना भवति। किन्तु काव्यगता या वर्णना वर्तते तत्र लोकोत्तरता कथम आगच्छति। तत्र कारणं वर्तते कि अत्र दोषाभावः अपेक्ष्यते एवं गुणाभिव्यञ्जकत्वम् अपेक्ष्यते एवं अलङ्कारयोगः अपेक्षितः भवति। अलङ्कारयोगस्तु सर्वत्र अपेक्षितः भवति मम्मटमतेपि। किन्तु अलङ्कारस्य क्वचित् अस्फुटत्वं क्वचिच्च स्फुटत्वम् एतदेव मम्मटेन प्रतिपाद्यते। अनलंकृति इत्यत्र नय ईषदर्थे वर्तते अस्फुटार्थे वर्तते। अत्र प्रमाणं वृत्तिग्रन्थः एव अयं वर्तते कि स्फुटालंकार विरहेपि न काव्यत्व हानिः। तर्हि दोषाभाववत्वे सति गुणाभिव्यञ्जकत्वे सति अस्फुटालंकारवत्वे सति स्फुटालंकारवत्वे च सति शब्दार्थ युगलत्वं काव्यत्वम् इत्यर्थः पर्यवस्यति। तत्र अलंकारस्य अस्फुटत्वं कुत्र वर्तते इति उदाहरणम् अग्रे दीयते
यथा यः कौमारहरः स एव हि वरः इत्यादि। अत्र अग्रे लिख्यते अत्र स्फुटो न कश्चिद् अलङ्कारः, कि अत्र कश्चिदपि अलङ्कारः स्फुटः नास्ति। अस्मिन् पद्ये केषां केषाम् अलङ्काराणां सम्भावना अस्ति, तेषाम् अलङ्काराणाम् अस्फुटता केन केन कारणेन वर्तते इति टीकासु बहुधा प्रतिपादितम्। किन्तु अस्फुटत्वस्य कस्यचिदपि अलङ्कारस्य अस्फुटत्वस्य यत्र कारणं वर्तते कवितात्पर्या विषयत्वम्। कवेः अत्र तात्पर्यं शृङ्गाररसे वर्तते, न तु कस्मिंश्चित् अलङ्कारे। अलङ्काराः नाम स्वयमेव प्रतिभावशात् तत्र परापतन्तु, किन्तु कवितात्पर्यविषयता नास्ति, अतः अस्फुटता वर्तते।